श्रीगणेशाय नमः। अथ श्रीमङ्गलस्तोत्रम्। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्माविरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अंगारकमहाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमाशु विनाशय ऋणरोगादिदारिद्र्यं ये चान्येह्यपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति ह्यपरो धनदो युवा। अथ श्रीमङ्गलचण्डिका स्तोत्रम्। ॐ ह्रीं श्रीं क्लीं सर्वपूज्ये देवी मङ्गलचण्डिके ऐं क्रूं फट् स्वाहेत्येवं चाप्येकविंशाक्षरो मनुः पूज्यः कल्पतरुश्चैव भक्तानां सर्वकामदः दशलक्षजपेनैव मन्त्रसिद्धिर्भवेन्द्रिणां मन्त्रसिद्धिर्भवेद् यस्य स विष्णुः सर्वकामदः ध्यानं च श्रूयतां ब्रह्मन् वेदोक्तं सर्वसम्मतं देवीं षोडशवर्षीयां रम्यां सुस्थिरयौवनां सर्वरूपगुणाढ्यां च कोमलाङ्गीं मनोहरां श्वेतचम्पकवर्णाभां चन्द्रकोटिसमप्रभां वहनिशुद्धांशुकाधानां रत्नभूषणभूषितां बिभ्रतीं कवरीभारं मल्लिकामाल्यभूषितां बिम्बोष्टीं सुदतीं शुद्धां शरत्पद्मनिभाननां ईषद्धास्य प्रसन्नास्यां सुनीलोत्पललोचनां जगद्धात्रीं च दात्रीं च सर्वेभ्यः सर्वसम्पदां संसारसागरे घोरे पीतरूपां वरां भजे देव्याश्च ध्यानमित्येवं स्तवनं श्रूयतां मुने प्रयतः सङ्कटग्रस्तो येन तुष्टाव शङ्करः शङ्कर उवाच रक्ष रक्ष जगन्मातर देवी मङ्गलचण्डिके संहर्त्री विपदां राशिर्हर्षमङ्गलकारिके हर्षमङ्गलदक्षे च हर्षमङ्गलचण्डिके शुभे मङ्गलदक्षे च शुभमङ्गलचण्डिके मङ्गले मङ्गलार्हे च सर्वमङ्गलमङ्गले सतां मङ्गलदे देवी सर्वेषां मङ्गलालये पूज्या मङ्गलवारे च मङ्गलाभीष्टदैवते पूज्ये मङ्गलभूपस्य मनुवंशस्य सन्ततं मङ्गलाधिष्ठात्री देवी
मङ्गलानां च मङ्गले संसारमङ्गलाधारे मोक्षमङ्गलदायिनि सारे च मङ्गलाधारे पारे त्वं सर्वकर्मणां प्रतिमङ्गलवारे च पूज्ये त्वं मङ्गलप्रदे स्तोत्रेणानेन शम्भुश्च स्तुत्वा मङ्गलचण्डिकां प्रतिमङ्गलवारे च पूजां कृत्वा गतः शिवः देव्याश्च मङ्गलस्तोत्रं यः शृणोति समाहितः तन्मङ्गलं भवेच्छश्वन् न भवेत् तन्मङ्गलं प्रथमे पूजिता देवी शम्भुना सर्वमङ्गला द्वितीये पूजिता देवी मङ्गलेन ग्रहेण च तृतीये पूजिता भद्रा मङ्गलेन नृपेण च चतुर्थे मङ्गले वारे सुन्दरीभिश्च पूजिता पञ्चमे मङ्गलाकाङ्क्षैर्नरैर्मङ्गलचण्डिका पूजिता प्रतिविश्वेषु विश्वेशैः पूजिता सदा ततः सर्वत्र सम्पूज्य सा बभूव सुरेश्वरी देवादिभिश्च मुनिभिर्मनुभिर्मानवैर्मुने देव्याश्च मङ्गलस्तोत्रं यः शृणोति समाहितः तन्मङ्गलं भवेच्छश्वन् न भवेत् तन्मङ्गलं वर्धन्ते तत्पुत्रपौत्रा मङ्गलं च दिने दिने। अथ श्री काली शतनाम स्तोत्रम्। भैरव उवाच शतनाम प्रवक्ष्यामि कालिकाया वरानने यस्य प्रपठनाद्वाग्मी सर्वत्र विजयी भवेत्। ॐ काली कपालिनी कान्ता कामदा कामसुन्दरी कालरात्रिः कालिका च कालभैरव पूजिता कुरुकुल्ला कामिनी च कमनीयस्वभाविनी कुलीना कुलकर्त्री च कुलवर्त्म प्रकाशिनी कस्तूरी रसनीला च काम्या कामस्वरूपिणी ककारवर्णनिलया कामधेनुः करालिका कुलकान्ता करालास्या कामार्ता च कलावती कृशोदरी च कामाख्या कौमारी कुलपालिनी कुलजा कुलकन्या च कुलहा कुलपूजिता कामेश्वरी कामकान्ता कुञ्जरेश्वरगामिनी कामदात्री कामहर्त्री कृष्णा चैव कपर्दिनी कुमुदा कृष्णदेहा च कालिन्दी कुलपूजिता काश्यपी कृष्णमाता च कुलिशाङ्गी कला तथा क्रीमरूपा कुलगम्या च कमला कृष्णपूजिता कृशाङ्गी किन्नरी कर्त्री कलकण्ठी च कार्तिकी कम्बुकण्ठी कौलिनी च कुमुदा कामजीविनी कुलस्त्री कीर्तिका कृत्या कीर्तिश्च कुलपालिका कामदेव कलाकल्प लता कामाङ्गवर्धिनी कुन्ता च कुमुदप्रीता कदम्बकुसुमोत्सुका कादम्बिनी कमलिनी कृष्णानन्दप्रदायिनी कुमारी पूजनरता कुमारी गणशोभिता कुमारी रञ्जनरता कुमारी व्रतधारिणी कंकाली कमनीया च कामशास्त्रविशारदा कपालखट्वाङ्गधरा कालभैरवरूपिणी कोटरी कोटराक्षी च काशी कैलासवासिनी कात्यायनी कार्यकरी काव्यशास्त्रप्रमोदिनी कामाकर्षणरूपा च कामपीठनिवासिनी कंकिनी काकिनी क्रीडा कुत्सिता कलहप्रिया कुण्डगोलोद्भवप्राणा कौशिकी कीर्तिवर्धिनी कुम्भस्तनी कटाक्षा च काव्या कोकनदप्रिया कान्तारवासिनी कान्तिः कठिना कृष्णवल्लभा इति ते कथितं देवी गुह्याद् गुह्यतरं परम्
प्रपठेद्य इदं नित्यं कालीनाम शताष्टकं त्रिषु लोकेषु देवेशि तस्यासाध्यं न विद्यते प्रातः काले च मध्याह्ने सायाह्ने च सदा निशि यः पठेत् परया भक्त्या कालीनाम शताष्टकं कालिका तस्य गेहे च संस्थानं कुरुते सदा शून्यागारे श्मशाने वा प्रान्तरे जलमध्यतः वहनि मध्ये च संग्रामे तथा प्राणस्य संशये शताष्टकं जपन्मन्त्री लभते क्षेममुत्तमम् कालीं संस्थाप्य विधिवत् स्तुत्वा नाम शताष्टकैः साधकसिद्धिमाप्नोति कालिकायाः प्रसादतः। अथ श्री संकटमोचन हनुमानाष्टकम्। ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टावभक्तरक्षणं धनुर्बाणधरो वीरः सीतालक्ष्मणसंयुतः रामचन्द्रः सहायो मां किं करिष्यत्ययुयं मम ॐ हनुमान् अञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निरहताखिलराक्षसाः श्रीरामहृदयानन्द विपत्तौ शरणं तव लक्ष्मणे निहिते भूमौ नीत्वा द्रोणाचलं युतं यया जीवितं वानाद्य ता शक्तिं प्रकटीं कुरु येन लङ्केश्वरो वीरो निःशङ्कः विजितस्त्वया दुरनिरीक्ष्योऽपि देवानि तद्बलं दर्शयाधुना यया लङ्कां प्रविश्य त्वं ज्ञातवान् जानकी स्वयं रावणान्तःपुरेत्युग्रे एतां बुद्धिं प्रकटीकुरु रुद्रावतार भक्तार्ति विमोचन महाभुज कपिराज प्रसन्नस्त्वं शरणं तव रक्ष माम् इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलं ग्रहभूतार्दिते घोरे रणे राजभयेऽथवा त्रिवारं पठेन्नाच्छीघ्रं नरो मुच्येत। अथ श्री मंगलस्तोत्रम्। मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मा विरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अंगारकमहाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमाशु विनाशय ऋणरोगादिदारिद्र्यं ये चान्येह्यपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन
शत्रूणां च भयात्ततः। एभिर्द्वादशभिः श्लोकैर् यः स्तौति च धरासुतं महतीं श्रियमाप्नोति ह्यपरो धनदो युवा। अथ श्री मंगलचंडिका स्तोत्रम्। ओम ह्रीं श्रीं क्लीं सर्वपूज्ये देवी मंगलचंडिके ऐं क्रूं फट् स्वाहेत्येवं चाप्येकविंशाक्षरो मनुः। पूज्यः कल्पतरुश्चैव भक्तानां सर्वकामदः। दशलक्षजपेनैव मन्त्रसिद्धिर्भवेन्नृणां। मन्त्रसिद्धिर्भवेद् यस्य स विष्णुः सर्वकामदः। ध्यानं च श्रूयतां ब्रह्मन् वेदोक्तं सर्वसम्मतं। देवीं षोडशवर्षीयां रम्यां सुस्थिरयौवनां सर्वरूपगुणाढ्यां च कोमलाङ्गीं मनोहरां श्वेतचम्पकवर्णाभां चन्द्रकोटिसमप्रभां वहनिशुद्धांशुकाधानां रत्नभूषणभूषितां बिभ्रतीं कवरीभारं मल्लिकामाल्यभूषितां बिम्बोष्टीं सुदतीं शुद्धां शरत्पद्मनिभाननाम् ईषद्धास्य प्रसन्नास्यां सुनीलोत्पललोचनां जगद्धात्रीं च दात्रीं च सर्वेभ्यः सर्वसम्पदां संसारसागरे घोरे पीतरूपां वरां भजे। देव्याश्च ध्यानमित्येवं स्तवनं श्रूयतां मुने प्रयतः सङ्कटग्रस्तो येन तुष्टाव शङ्करः। शङ्कर उवाच रक्ष रक्ष जगन्मातर देवी मङ्गलचण्डिके संहर्त्री विपदां राशिर्हर्षमङ्गलकारिके। हर्षमङ्गलदक्षे च हर्षमङ्गलचण्डिके शुभे मङ्गलदक्षे च शुभमङ्गलचण्डिके। मङ्गले मङ्गलार्हे च सर्वमङ्गलमङ्गले सतां मङ्गलदे देवी सर्वेषां मङ्गलालये। पूज्या मङ्गलवारे च मङ्गलाभीष्टदैवते पूज्ये मङ्गलभूपस्य मनुवंशस्य सन्ततं। मङ्गलाधिष्ठात्री देवी मङ्गलानां च मङ्गले संसारमङ्गलाधारे मोक्षमङ्गलदायिनी। सारे च मङ्गलाधारे पारे त्वं सर्वकर्मणां प्रतिमङ्गलवारे च पूज्ये त्वं मङ्गलप्रदे। स्तोत्रेणानेन शम्भुश्च स्तुत्वा मङ्गलचण्डिकां प्रतिमङ्गलवारे च पूजां कृत्वा गतः शिवः। देव्याश्च मङ्गलस्तोत्रं यः शृणोति समाहितः तन्मङ्गलं भवेच्छश्वन् न भवेत्तद्मङ्गलं। प्रथमे पूजिता देवी शम्भुना सर्वमङ्गला। द्वितीये पूजिता देवी मङ्गलेन ग्रहेण च। तृतीये पूजिता भद्रा मङ्गलेन नृपेण च। चतुर्थे मङ्गले वारे सुन्दरीभिश्च पूजिता। पञ्चमे मङ्गलाकाङ्क्षैर्नरैर्मङ्गलचण्डिका पूजिता प्रतिविश्वेषु विश्वेशैः पूजिता सदा। ततः सर्वत्र सम्पूज्य सा बभूव सुरेश्वरी। देवादिभिश्च मुनिभिर्मनुभिर्मानवैर्मुने। देव्याश्च मङ्गलस्तोत्रं यः शृणोति समाहितः तन्मङ्गलं भवेच्छश्वन् न भवेत्तद्मङ्गलं। वर्धन्ते तत्पुत्रपौत्रा मङ्गलं च दिने दिने। अथ श्री काली शतनाम स्तोत्रम्। भैरव उवाच शतनाम प्रवक्ष्यामि कालिकाया वरानने। यस्य प्रपठनाद्वाग्मी सर्वत्र विजयी भवेत्। ॐ काली कपालिनी कान्ता कामदा कामसुन्दरी
कालरात्रिः कालिका च कालभैरवपूजिता कुरुकुल्ला कामिनी च कमनीयस्वभाविनी कुलीनाकुलकर्त्री च कुलवर्त्मप्रकाशिनी कस्तूरीरसनीला च काम्या कामस्वरूपिणी ककारवर्णनिलया कामधेनुः करालिका कुलकान्ता करालास्या कामार्ता च कलावती कृशोदरी च कामाख्या कौमारी कुलपालिनी कुलजा कुलकन्या च कुलहा कुलपूजिता कामेश्वरी कामकान्ता कुञ्जरेश्वरगामिनी कामदात्री कामहर्त्री कृष्णा चैव कपर्दिनी कुमुदा कृष्णदेहा च कालिन्दी कुलपूजिता काश्यपी कृष्णमाता च कुलिशांगी कला तथा क्रीमरूपा कुलगम्या च कमला कृष्णपूजिता कृशांगी किन्नरी कर्त्री कलकंठी च कार्तिकी कम्बुकंठी कौलिनी च कुमुदा कामजीविनी कुलस्त्री कीर्तिका कृत्या कीर्तिश्च कुलपालिका कामदेव कलाकल्प लता कामांगवर्धिनी कुन्ता च कुमुदप्रीता कदम्बकुसुमोत्सुका कादम्बिनी कमलिनी कृष्णानन्दप्रदायिनी कुमारी पूजनरता कुमारी गणशोभिता कुमारी रंजनरता कुमारी व्रतधारिणी कंकाली कमनीया च कामशास्त्रविशारदा कपालखट्वांगधरा कालभैरवरूपिणी कोटरी कोटराक्षी च काशी कैलासवासिनी कात्यायनी कार्यकरी काव्यशास्त्रप्रमोदिनी कामाकर्षणरूपा च कामपीठनिवासिनी कंकिनी काकिनी क्रीडा कुत्सिता कलहप्रिया कुण्डगोलोद्भवप्राणा कौशिकी कीर्तिवर्धिनी कुम्भस्तनी कटाक्षा च काव्या कोकनदप्रिया कान्तारवासिनी कान्तिः कठिना कृष्णवल्लभा इति ते कथितं देवी गुह्याद्गुह्यतरं परम् प्रपठेद्य इदं नित्यं कालीनाम शताष्टकं त्रिषु लोकेषु देवेशि तस्या साध्यं न विद्यते प्रातः काले च मध्याह्ने सायाह्ने च सदा निशि यः पठेत् परया भक्त्या कालीनाम शताष्टकं कालिका तस्य गेहे च संस्थानं कुरुते सदा शून्यागारे श्मशाने वा प्रान्तरे जलमध्यतः वहनि मध्ये च संग्रामे तथा प्राणस्य संशये शताष्टकं जपन्मन्त्री लभते क्षेममुत्तमं कालीं संस्थाप्य विधिवत् स्तुत्वा नाम शताष्टकैः साधकसिद्धिमाप्नोति कालिकायाः प्रसादतः। अथ श्री संकटमोचन हनुमानाष्टकम्। ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टावभक्तरक्षणं धनुर्बाणधरो वीरः सीतालक्ष्मणसंयुतः रामचन्द्रः सहायो मां किं करिष्यत्ययुयं मम ॐ हनुमान् अंजनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निर्हताखिलराक्षसाः श्रीराम हृदयानन्द विपत्तौ शरणं तव लक्ष्मणे निहिते भूमौ नीत्वा द्रोणाचलं युतं यया जीवितं वानाद्य ता शक्तिं प्रकटीं कुरु येन लङ्केश्वरो वीरो निःशङ्कः विजितस्त्वया दुर्निरीक्ष्योऽपि देवानि तद्बलं दर्शयाधुना
यया लङ्कां प्रविश्य त्वं ज्ञातवान् जानकी स्वयं रावणान्तःपुरेत्युग्रे एतां बुद्धिं प्रकटीकुरु रुद्रावतार भक्तार्ति विमोचन महाभुज कपिराज प्रसन्नस्त्वं शरणं तव रक्ष माम् इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलम् ग्रहभूतार्दिते घोरे रणे राजभयेऽथवा त्रिवारं पठेन्नाच्छीघ्रं नरो मुच्येत अथ श्री मंगलस्तोत्रम् मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्माविरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अंगारकमहाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमाशु विनाशय ऋणरोगादिदारिद्र्यं ये चान्येह्यपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति ह्यपरो धनदो युवा अथ श्री मंगलचंडिका स्तोत्रम् ओम ह्रीं श्रीं क्लीं सर्वपूज्ये देवी मंगलचंडिके ऐं क्रूं फट् स्वाहेत्येवं चाप्येकविंशाक्षरो मनुः पूज्यः कल्पतरुश्चैव भक्तानां सर्वकामदः दशलक्षजपेनैव मन्त्रसिद्धिर्भवेन्नृणां मन्त्रसिद्धिर्भवेद् यस्य स विष्णुः सर्वकामदः ध्यानं च श्रूयतां ब्रह्मन् वेदोक्तं सर्वसम्मतं देवीं षोडशवर्षीयां रम्यां सुस्थिरयौवनां सर्वरूपगुणाढ्यां च कोमलाङ्गीं मनोहरां श्वेतचम्पकवर्णाभां चन्द्रकोटिसमप्रभां वहनिशुद्धांशुकाधानां रत्नभूषणभूषितां बिभ्रतीं कवरीभारं मल्लिकामाल्यभूषितां बिम्बोष्टीं सुदतीं शुद्धां शरत्पद्मनिभाननाम् ईषद्धास्य प्रसन्नास्यां सुनीलोत्पललोचनां जगद्धात्रीं च दात्रीं च सर्वेभ्यः सर्वसम्पदां संसारसागरे घोरे पीतरूपां वरां भजे देव्याश्च ध्यानमित्येवं स्तवनं श्रूयतां मुने प्रयतः सङ्कटग्रस्तो येन तुष्टाव शङ्करः शङ्कर उवाच रक्ष रक्ष जगन्मातर
देवी मङ्गलचण्डिके संहर्त्री विपदां राशिर्हर्षमङ्गलकारिके हर्षमङ्गलदक्षे च हर्षमङ्गलचण्डिके शुभे मङ्गलदक्षे च शुभमङ्गलचण्डिके मङ्गले मङ्गलार्हे च सर्वमङ्गलमङ्गले सतां मङ्गलदे देवी सर्वेषां मङ्गलालये पूज्या मङ्गलवारे च मङ्गलाभीष्टदैवते पूज्ये मङ्गलभूपस्य मनुवंशस्य सन्ततं मङ्गलाधिष्ठात्रिदेवी मङ्गलानां च मङ्गले संसारमङ्गलाधारे मोक्षमङ्गलदायिनी सारे च मङ्गलाधारे पारे त्वं सर्वकर्मणां प्रतिमङ्गलवारे च पूज्ये त्वं मङ्गलप्रदे स्तोत्रेणानेन शम्भुश्च स्तुत्वा मङ्गलचण्डिकां प्रतिमङ्गलवारे च पूजां कृत्वा गतः शिवः देव्याश्च मङ्गलस्तोत्रं यः शृणोति समाहितः तन्मङ्गलं भवेच्छश्वन् न भवेत्तद्मङ्गलं प्रथमे पूजिता देवी शम्भुना सर्वमङ्गला द्वितीये पूजिता देवी मङ्गलेन ग्रहेण च तृतीये पूजिता भद्रा मङ्गलेन नृपेण च चतुर्थे मङ्गले वारे सुन्दरीभिश्च पूजिता पञ्चमे मङ्गलाकाङ्क्षैर्नरैर्मङ्गलचण्डिका पूजिता प्रतिविश्वेषु विश्वेशैः पूजिता सदा ततः सर्वत्र सम्पूज्य सा बभूव सुरेश्वरी देवादिभिश्च मुनिभिर्मनुभिर्मानवैर्मुने देव्याश्च मङ्गलस्तोत्रं यः शृणोति समाहितः तन्मङ्गलं भवेच्छश्वन् न भवेत्तद्मङ्गलं वर्धन्ते तत्पुत्रपौत्रा मङ्गलं च दिने दिने। अथ श्री काली शतनाम स्तोत्र। भैरव उवाच शतनाम प्रवक्ष्यामि कालिकाया वरानने यस्य प्रपठनाद्वाग्मी सर्वत्र विजयी भवेत्। ॐ काली कपालिनी कान्ता कामदा कामसुन्दरी कालरात्रिः कालिका च कालभैरव पूजिता कुरुकुल्ला कामिनी च कमनीयस्वभाविनी कुलीना कुलकर्त्री च कुलवर्त्म प्रकाशिनी कस्तूरी रसनीला च काम्या कामस्वरूपिणी ककारवर्णनिलया कामधेनुः करालिका कुलकान्ता करालास्या कामार्ता च कलावती कृशोदरी च कामाख्या कौमारी कुलपालिनी कुलजा कुलकन्या च कुलहा कुलपूजिता कामेश्वरी कामकान्ता कुञ्जरेश्वरगामिनी कामदात्री कामहर्त्री कृष्णा चैव कपर्दिनी कुमुदा कृष्णदेहा च कालिन्दी कुलपूजिता काश्यपी कृष्णमाता च कुलिशाङ्गी कला तथा क्रीमरूपा कुलगम्या च कमला कृष्णपूजिता कृशाङ्गी किन्नरी कर्त्री कलकण्ठी च कार्तिकी कम्बुकण्ठी कौलिनी च कुमुदा कामजीविनी कुलस्त्री कीर्तिका कृत्या कीर्तिश्च कुलपालिका कामदेव कलाकल्प लता कामाङ्गवर्धिनी कुन्ता च कुमुदप्रीता कदम्बकुसुमोत्सुका कादम्बिनी कमलिनी कृष्णानन्दप्रदायिनी कुमारी पूजनरता कुमारी गणशोभिता कुमारी रञ्जनरता कुमारी व्रतधारिणी कंकाली कमनीया च कामशास्त्रविशारदा कपालखट्वाङ्धरा कालभैरवरूपिणी
कोटरी कोटराक्षी च काशी कैलासवासिनी कात्यायनी कार्यकरी काव्यशास्त्रप्रमोदिनी कामाकर्षणरूपा च कामपीठनिवासिनी कंकिनी काकिनी क्रीडा कुत्सिता कलहप्रिया कुण्डगोलोद्भवप्राणा कौशिकी कीर्तिवर्धिनी कुम्भस्तनी कटाक्षा च काव्या कोकनदप्रिया कान्तारवासिनी कान्तिः कठिना कृष्णवल्लभा इति ते कथितं देवी गुह्याद् गुह्यतरं परम् प्रपठिद्य इदं नित्यं कालीनाम शताष्टकं त्रिषु लोकेषु देवेशि तस्या साध्यं न विद्यते प्रातः काले च मध्याह्ने सायाह्ने च सदा निशि यः पठेत् परया भक्त्या कालीनाम शताष्टकं कालिका तस्य गेहे च संस्थानं कुरुते सदा शून्यागारे श्मशाने वा प्रान्तरे जलमध्यतः वहनि मध्ये च संग्रामे तथा प्राणस्य संशये शताष्टकं जपन्मन्त्री लभते क्षेममुत्तमं कालीं संस्थाप्य विधिवत् स्तुत्वा नाम शताष्टकैः साधकसिद्धिमाप्नोति कालिकायाः प्रसादतः। अथ श्री संकटमोचन हनुमानाष्टकम्। ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टावभक्तरक्षणं धनुर्बाणधरो वीरः सीतालक्ष्मणसंयुतः रामचन्द्रः सहायो मां किं करिष्यत्ययुयं मम ॐ हनुमान् अंजनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निर्हताखिलराक्षसाः श्रीराम हृदयानन्द विपत्तौ शरणं तव लक्ष्मणे निहिते भूमौ नीत्वा द्रोणाचलं युतं यया जीवितं वानाद्य ता शक्तिं प्रकटीं कुरु येन लङ्केश्वरो वीरो निःशङ्कः विजितस्त्वया दुर्निरीक्ष्योऽपि देवानि तद्बलं दर्शयाधुना यया लङ्कां प्रविश्य त्वं ज्ञातवान् जानकी स्वयं रावणान्तःपुरेत्युग्रे एतां बुद्धिं प्रकटीकुरु रुद्रावतार भक्तार्ति विमोचन महाभुज कपिराज प्रसन्नस्त्वं शरणं तव रक्ष माम् इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलम् ग्रहभूतार्दिते घोरे रणे राजभयेऽथवा त्रिवारं पठेन्नाच्छीघ्रं नरो मुच्येत संकटात्। अथ श्री मंगल स्तोत्रम्। मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मा विरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अंगारक महाभाग भगवन् भक्तवत्सल
त्वां नमामि ममाशेष मृणमाशु विनाशय ऋणरोगादिदारिद्र्यं ये चान्येह्यपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति ह्यपरो धनदो युवा। अथ श्री मंगलचंडिका स्तोत्रम्। ओम ह्रीं श्रीं क्लीं सर्वपूज्ये देवी मंगलचंडिके ऐं क्रूं फट् स्वाहेत्येवं चाप्येकविंशाक्षरो मनुः पूज्यः कल्पतरुश्चैव भक्तानां सर्वकामदः दशलक्षजपेनैव मन्त्रसिद्धिर्भवेन्द्रिणां मन्त्रसिद्धिर्भवेद् यस्य स विष्णुः सर्वकामदः ध्यानं च श्रूयतां ब्रह्मन् वेदोक्तं सर्वसम्मतं देवीं षोडशवर्षीयां रम्यां सुस्थिरयौवनां सर्वरूपगुणाढ्यां च कोमलाङ्गीं मनोहरां श्वेतचम्पकवर्णाभां चन्द्रकोटिसमप्रभां वहनिशुद्धांशुकाधानां रत्नभूषणभूषितां बिभ्रतीं कवरीभारं मल्लिकामाल्यभूषितां बिम्बोष्टीं सुदतीं शुद्धां शरत्पद्मनिभाननाम् ईषद्धास्य प्रसन्नास्यां सुनीलोत्पललोचनां जगद्धात्रीं च दात्रीं च सर्वेभ्यः सर्वसम्पदां संसारसागरे घोरे पीतरूपां वरां भजे देव्याश्च ध्यानमित्येवं स्तवनं श्रूयतां मुने प्रयतः सङ्कटग्रस्तो येन तुष्टाव शङ्करः शङ्कर उवाच रक्ष रक्ष जगन्मातर देवी मंगलचंडिके संहर्त्री विपदां राशिर्हर्षमङ्गलकारिके हर्षमङ्गलदक्षे च हर्षमङ्गलचण्डिके शुभे मङ्गलदक्षे च शुभमङ्गलचण्डिके मङ्गले मङ्गलार्हे च सर्वमङ्गलमङ्गले सतां मङ्गलदे देवी सर्वेषां मङ्गलालये पूज्या मङ्गलवारे च मङ्गलाभीष्टदैवते पूज्ये मङ्गलभूपस्य मनुवंशस्य सन्ततं मङ्गलाधिष्ठात्रिदेवी मङ्गलानां च मङ्गले संसारमङ्गलाधारे मोक्षमङ्गलदायिनी सारे च मङ्गलाधारे पारे त्वं सर्वकर्मणां प्रतिमङ्गलवारे च पूज्ये त्वं मङ्गलप्रदे स्तोत्रेणानेन शम्भुश्च स्तुत्वा मङ्गलचण्डिकां प्रतिमङ्गलवारे च पूजां कृत्वा गतः शिवः देव्याश्च मङ्गलस्तोत्रं यः शृणोति समाहितः तन्मङ्गलं भवेच्छस्वन् न भवेत्तद्मङ्गलं प्रथमे पूजिता देवी शम्भुना सर्वमङ्गला द्वितीये पूजिता देवी मङ्गलेन ग्रहेण च तृतीये पूजिता भद्रा मङ्गलेन नृपेण च चतुर्थे मङ्गले वारे सुन्दरीभिश्च पूजिता पंचमे मङ्गलाकाङ्क्षैर्नरैर्मङ्गलचण्डिका पूजिता प्रतिविश्वेषु विश्वेशैः पूजिता सदा ततः सर्वत्र सम्पूज्य सा बभूव सुरेश्वरी
देवादिभिश्च मुनिभिर्मनुभिर्मानवैर्मुने देव्याश्च मङ्गलस्तोत्रम् यः शृणोति समाहितः तन्मङ्गलं भविष्यस्वन् न भवेत् तदमङ्गलम् वर्धन्ते तत्पुत्रपौत्रा मङ्गलं च दिने दिने। अथ श्री काली शतनाम स्तोत्र। भैरव उवाच शतनाम प्रवक्ष्यामि कालिकाया वरानने यस्य प्रपठनाद्वाग्मी सर्वत्र विजयी भवेत्। ॐ काली कपालिनी कान्ता कामदा कामसुन्दरी कालरात्रिः कालिका च कालभैरव पूजिता कुरुकुल्ला कामिनी च कमनीय स्वभाविनी कुलीना कुलकर्त्री च कुलवर्त्म प्रकाशिनी कस्तूरी रसनीला च काम्या कामस्वरूपिणी ककारवर्णनिलया कामधेनुः करालिका कुलकान्ता करालास्या कामार्ता च कलावती कृशोदरी च कामाख्या कौमारी कुलपालिनी कुलजा कुलकन्या च कुलहा कुलपूजिता कामेश्वरी कामकान्ता कुञ्जरेश्वरगामिनी कामदात्री कामहर्त्री कृष्णा चैव कपर्दिनी कुमुदा कृष्णदेहा च कालिन्दी कुलपूजिता काश्यपी कृष्णमाता च कुलिशांगी कला तथा क्रीमरूपा कुलगम्या च कमला कृष्णपूजिता कृशांगी किन्नरी कर्त्री कलकंठी च कार्तिकी कम्बुकंठी कौलिनी च कुमुदा कामजीविनी कुलस्त्री कीर्तिका कृत्या कीर्तिश्च कुलपालिका कामदेव कलाकल्प लता कामांगवर्धिनी कुन्ता च कुमुदप्रीता कदम्बकुसुमोत्सुका कादम्बिनी कमलिनी कृष्णानन्दप्रदायिनी कुमारी पूजनरता कुमारी गणशोभिता कुमारी रंजनरता कुमारी व्रतधारिणी कंकाली कमनीया च कामशास्त्रविशारदा कपालखट्वाङ्धरा कालभैरवरूपिणी कोटरी कोटराक्षी च काशी कैलासवासिनी कात्यायनी कार्यकरी काव्यशास्त्रप्रमोदिनी कामाकर्षणरूपा च कामपीठनिवासिनी कंकिनी काकिनी क्रीडा कुत्सिता कलहप्रिया कुण्डगोलोद्भवप्राणा कौशिकी कीर्तिवर्धिनी कुम्भस्तनी कटाक्षा च काव्या कोकनदप्रिया कान्तारवासिनी कान्तिः कठिना कृष्णवल्लभा इति ते कथितं देवी गुह्याद्गुह्यतरं परम् प्रपठेद्य इदं नित्यं कालीनाम शताष्टकं त्रिषु लोकेषु देवेशि तस्या साध्यं न विद्यते प्रातः काले च मध्याह्ने सायाह्ने च सदा निशि यः पठेत् परया भक्त्या कालीनाम शताष्टकं कालिका तस्य गेहे च संस्थानं कुरुते सदा शून्यागारे श्मशाने वा प्रान्तरे जलमध्यतः वहनि मध्ये च संग्रामे तथा प्राणस्य संशये शताष्टकं जपन्मन्त्री लभते क्षेममुत्तमम् कालीं संस्थाप्य विधिवत् स्तुत्वा नाम शताष्टकैः साधकसिद्धिमाप्नोति कालिकायाः प्रसादतः। अथ श्री संकटमोचन हनुमानाष्टकम्। ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टावभक्तरक्षणं धनुर्बाणधरो वीरः सीतालक्ष्मणसंयुतः
रामचन्द्रः सहायो मां किं करिष्यत्ययुयं मम। ॐ हनुमान् अञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निर्हताखिलराक्षसाः। श्रीरामहृदयानन्द विपत्तौ शरणं तव। लक्ष्मणे निहिते भूमौ नीत्वा द्रोणाचलं युतं। यया जीवितं वानाद्य ता शक्तिं प्रकटीं कुरु। येन लङ्केश्वरो वीरो निःशङ्कः विजितस्त्वया। दुर्निरीक्ष्योऽपि देवानि तद्बलं दर्शयाधुना। यया लङ्कां प्रविश्य त्वं ज्ञातवान् जानकी स्वयं। रावणान्तःपुरेत्युग्रे एतां बुद्धिं प्रकटीकुरु। रुद्रावतार भक्तार्ति विमोचन महाभुज। कपिराज प्रसन्नस्त्वं शरणं तव रक्ष माम्। इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलम्। ग्रहभूतार्दिते घोरे रणे राजभयेऽथवा त्रिवारं पठेन्नाच्छीघ्रं नरो मुच्येत। अथ श्रीमङ्गलस्तोत्रम्। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्माविरोधकः। लोहितो लोहिताक्षश्च सामगानां कृपाकरः। धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः। अङ्गारको यमश्चैव सर्वरोगापहारकः। वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा नृभिः। न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अङ्गारकमहाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमाशु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्येह्यपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात्। विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा। तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः। ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः। एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति ह्यपरो धनदो युवा। अथ श्रीमङ्गलचण्डिका स्तोत्रम्। ॐ ह्रीं श्रीं क्लीं सर्वपूज्ये देवी मङ्गलचण्डिके ऐं क्रूं फट् स्वाहेत्येवं चाप्येकविंशाक्षरो मनुः। पूज्यः कल्पतरुश्चैव भक्तानां सर्वकामदः। दशलक्षजपेनैव मन्त्रसिद्धिर्भवेन्नृणां। मन्त्रसिद्धिर्भवेद् यस्य स विष्णुः सर्वकामदः। ध्यानं च श्रूयतां ब्रह्मन् वेदोक्तं सर्वसम्मतं। देवीं षोडशवर्षीयां रम्यां सुस्थिरयौवनां सर्वरूपगुणाढ्यां च कोमलाङ्गीं मनोहरां। श्वेतचम्पकवर्णाभां चन्द्रकोटिसमप्रभां वहनि शुद्धांशुकाधानां रत्नभूषणभूषितां। बिभ्रतीं कवरीभारं
मल्लिका माल्यभूषितां बिम्बोष्टीं सुदतीं शुद्धां शरत्पद्मनिभाननाम् ईषद्धास्य प्रसन्नास्यां सुनीलोत्पललोचनां जगद्धात्रीं च दात्रीं च सर्वेभ्यः सर्वसम्पदां संसारसागरे घोरे पीतरूपां वरां भजे देव्याश्च ध्यानमित्येवं स्तवनं श्रूयतां मुने प्रयतः सङ्कटग्रस्तो येन तुष्टाव शङ्करः शङ्कर उवाच रक्ष रक्ष जगन्मातर देवी मङ्गलचण्डिके संहर्त्री विपदां राशिर्हर्षमङ्गलकारिके हर्षमङ्गलदक्षे च हर्षमङ्गलचण्डिके शुभे मङ्गलदक्षे च शुभमङ्गलचण्डिके मङ्गले मङ्गलार्हे च सर्वमङ्गलमङ्गले सतां मङ्गलदे देवी सर्वेषां मङ्गलालये पूज्या मङ्गलवारे च मङ्गलाभीष्टदैवते पूज्ये मङ्गलभूपस्य मनुवंशस्य सन्ततं मङ्गलाधिष्ठात्री देवी मङ्गलानां च मङ्गले संसारमङ्गलाधारे मोक्षमङ्गलदायिनी सारे च मङ्गलाधारे पारे त्वं सर्वकर्मणां प्रतिमङ्गलवारे च पूज्ये त्वं मङ्गलप्रदे स्तोत्रेणानेन शम्भुश्च स्तुत्वा मङ्गलचण्डिकां प्रतिमङ्गलवारे च पूजां कृत्वा गतः शिवः देव्याश्च मङ्गलस्तोत्रं यः शृणोति समाहितः तन्मङ्गलं भवेच्छश्वन् न भवेत्तद्मङ्गलं प्रथमे पूजिता देवी शम्भुना सर्वमङ्गला द्वितीये पूजिता देवी मङ्गलेन ग्रहेण च तृतीये पूजिता भद्रा मङ्गलेन नृपेण च चतुर्थे मङ्गले वारे सुन्दरीभिश्च पूजिता पञ्चमे मङ्गलाकाङ्क्षैर्नरैर्मङ्गलचण्डिका पूजिता प्रतिविश्वेषु विश्वेशैः पूजिता सदा ततः सर्वत्र सम्पूज्य सा बभूव सुरेश्वरी देवादिभिश्च मुनिभिर्मनुभिर्मानवैर्मुने देव्याश्च मङ्गलस्तोत्रं यः शृणोति समाहितः तन्मङ्गलं भवेच्छश्वन् न भवेत्तद्मङ्गलं वर्धन्ते तत्पुत्रपौत्रा मङ्गलं च दिने दिने। अथ श्री काली शतनाम स्तोत्रम्। भैरव उवाच शतनाम प्रवक्ष्यामि कालिकाया वरानने यस्य प्रपठनाद्वाग्मी सर्वत्र विजयी भवेत्। ॐ काली कपालिनी कान्ता कामदा कामसुन्दरी कालरात्रिः कालिका च कालभैरव पूजिता कुरुकुल्ला कामिनी च कमनीयस्वभाविनी कुलीना कुलकर्त्री च कुलवर्त्म प्रकाशिनी कस्तूरी रसनीला च काम्या कामस्वरूपिणी ककारवर्णनिलया कामधेनुः करालिका कुलकान्ता करालास्या कामार्ता च कलावती कृशोदरी च कामाख्या कौमारी कुलपालिनी कुलजा कुलकन्या च कुलहा कुलपूजिता कामेश्वरी कामकान्ता कुञ्जरेश्वरगामिनी कामदात्री कामहर्त्री कृष्णा चैव कपर्दिनी कुमुदा कृष्णदेहा च कालिन्दी कुलपूजिता काश्यपी कृष्णमाता च कुलिशाङ्गी कला तथा क्रीमरूपा कुलगम्या च कमला कृष्णपूजिता कृशाङ्गी किन्नरी कर्त्री कलकण्ठी च कार्तिकी कम्बुकण्ठी कौलिनी च कुमुदा कामजीविनी
कुलस्त्रीकीर्तिका कृत्या कीर्तिश्च कुलपालिका कामदेवकलाकल्प लता कामाङ्गवर्धिनी कुन्ता च कुमुदप्रीता कदम्बकुसुमोत्सुका कादम्बिनी कमलिनी कृष्णानन्दप्रदायिनी कुमारी पूजनरता कुमारी गणशोभिता कुमारी रञ्जनरता कुमारी व्रतधारिणी कंकाली कमनीया च कामशास्त्रविशारदा कपालखट्वाङ्धरा कालभैरवरूपिणी कोटरी कोटराक्षी च काशी कैलासवासिनी कात्यायनी कार्यकरी काव्यशास्त्रप्रमोदिनी कामाकर्षणरूपा च कामपीठनिवासिनी कंकिनी काकिनी क्रीडा कुत्सिता कलहप्रिया कुण्डगोलोद्भवप्राणा कौशिकी कीर्तिवर्धिनी कुम्भस्तनी कटाक्षा च काव्या कोकनदप्रिया कान्तारवासिनी कान्तिः कठिना कृष्णवल्लभा इति ते कथितं देवी गुह्याद्गुह्यतरं परम् प्रपठेद्य इदं नित्यं कालीनाम शताष्टकं त्रिषु लोकेषु देवेशि तस्या साध्यं न विद्यते प्रातः काले च मध्याह्ने सायाह्ने च सदा निशि यः पठेत् परया भक्त्या कालीनाम शताष्टकं कालिका तस्य गेहे च संस्थानं कुरुते सदा शून्यागारे श्मशाने वा प्रान्तरे जलमध्यतः वहनि मध्ये च संग्रामे तथा प्राणस्य संशये शताष्टकं जपन्मन्त्री लभते क्षेममुत्तमं कालीं संस्थाप्य विधिवत् स्तुत्वा नाम शताष्टकैः साधकसिद्धिमाप्नोति कालिकायाः प्रसादतः। अथ श्री संकटमोचन हनुमानाष्टकम्। ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टावभक्तरक्षणं धनुर्बाणधरो वीरः सीतालक्ष्मणसंयुतः रामचन्द्रः सहायो मां किं करिष्यत्ययुयं मम ॐ हनुमान् अंजनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निर्हताखिलराक्षसाः श्रीराम हृदयानन्द विपत्तौ शरणं तव लक्ष्मणे निहिते भूमौ नीत्वा द्रोणाचलं युतं यया जीवितं वानाद्य ता शक्तिं प्रकटीं कुरु येन लङ्केश्वरो वीरो निःशङ्कः विजितस्त्वया दुर्निरीक्ष्योऽपि देवानि तद्बलं दर्शयाधुना यया लङ्कां प्रविश्य त्वं ज्ञातवान् जानकी स्वयं रावणान्तःपुरेत्युग्रे एतां बुद्धिं प्रकटीकुरु रुद्रावतार भक्तार्ति विमोचन महाभुज कपिराज प्रसन्नस्त्वं शरणं तव रक्ष माम् इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलम् ग्रहभूतार्दिते घोरे रणे राजभयेऽथवा त्रिवारं पठेन्नाच्छीघ्रं नरो मुच्येत संकटात्